श्रीरङ्गनाथपादुकासहस्रं पद्धति 26 यन्त्रिकापद्धतिः अनुष्टु उदग्रयन्त्रिकां वन्दे पादुकां यन्निवेशनात् उपर्यपि पदं विष्णोः प्रत्यादिष्टप्रसाधनं वसन्तमालिका प्रसभं प्रतिरुध्य कण्टकातनुदे कूबरसम्पदं पुरस्तात् इन्द्रवज्र शङ्गे भवत्या सुभगं प्रतीकं रङ्गेशपादाङ्गुलिसङ्ग्रहार्थं त्राणाय पादावनि विष्टपानामाज्ञाकरी मङ्गुलिमुद्रिकां ते उपजाति अलङ्कृतं कर्णिकयोपरिष्ठा दुदग्रनालं तव यन्द्रिकांशं पद्मापदेः पदसरोजलक्ष्म्याः प्रत्येमि पादावनिकेलिपद्मं पुष्पिताग्रा उपरि विनिहितस्य केशवाङ्घ्रेरुपरि पदावनि यन्द्रिकात्मिका त्वम् इति तव महिमा लघूकरोति प्रणदसुरेश्वरशेखराधिरोहम् वसन्ततिलकम् नित्यं पदावनि निबद्धकिरीटशोभं पद्मालया परिचितं पदमुद्वहन्त्याः अङ्गीकरोति रुचिमङ्गुलियन्द्रिका ते साम्राज्यसम्पदनुरूपमिवादपत्रम् गीति प्रथमा कलेव भवती चरणावनिभादिरङ्गचन्द्रमसः शृङ्गोन्नतिरिव यत्र श्रियं विभावयदि यन्द्रिकायोगः इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे यन्द्रिकापद्धतिष्वद्विंशी।